कण्ठप्रेमपुत्राय गृही मम द्वां त्रिशं रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकरिणे वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वाभहारिणे गजानराय प्रभवे श्रीगणेशाय मङ्गलं पञ्चह यवङ्ग्याय पाशाङ्षधराय च श्रीमदे गजकन्माय श्रीगणेशाय मङ्गलं द्वैमातुराय बाला कडाय गुवाहाय श्रीगणेशाय मङ्गलम् कृष्णीशृङ्गाय याचिताय क्षिप्राविष्टातदाय सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गळम् विलम्बि यज्ञसूदाय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मय त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय मङ्गळम् सिन्दूरारम्यवर्णाय नागबन्धोदराय च े दुर्मुखाय मिथत्रे शिवात्मने सुमुखाय कदन्दाय श्रीगणेशाय मङ्गलं समस्तगणनाय विष्णुवे त्रयक्षाय फलत् चन्द्राय श्रीगणेशाय मङ्गलं चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय पूजाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलास्याय श्रेष्ठाय ऋणहरिणी उद्धण्ठधण्ठरोपाय श्रीगणेशाय मङ्गलम् कष्टाहर्ते द्विवेहाय भक्तिष्ठजयदायिनी विनायकाय विभवे य मङ्गलम् सच्चिदानन्दरूपाय निगुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डा सुपुत्राय श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीकण्ठप्रेमपुत्राय गी मम रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्दमोदारिणे वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलम् लम्बोधराय शान्दाय चन्द्रगर्वा गजाननाय प्रभवे प्रभवे श्रीगणेशाय मङ्गलं पञ्चहस्ताय वन्द्याय पाशाम्बुशधराय च श्रीमदे गजगन्माय श्रीगणेशाय मङ्गलं द्वैमातुराय मातुराय बालाय हेरङ्गाय महात्मने निकटाय खुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय याचिताय या क्षिप्राविष्टातदाय सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्बि यज्ञसोदाय सर्वविज्ञनिवारिणे दुर्वादलसुपूजाय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय मङ्गलम् सिन्दूरारम्यवर्णाय नागमन्दोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं विघ्नहर्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायै कदन्दाय श्रीगणेशाय मङ्गलं समस्तगणनाधाय विष्णुवेदूमये दवे त्रयक्षाय फलचन्द्राय श्रीगणेशाय मङ्गलम् चतुर्षीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय कूर्जाय श्रीगणेशाय मंगलं तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणि रूपाय धण्ठरूपाय श्रीगणेशाय मङ्गलम् कष्टाहर्ते द्विदेहाय भक्तिष्ठ जयदायिनी विनायकाय विभवे श्रीगणेशाय मङ्गलम् सत्य चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलं श्रीचामुण्डासुपुत्राय प्रसन्नवर्धनाय च श्री जराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीकण्ठप्रेमपुत्राय गोवि ृशं रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्दमोदकलारिणे वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलम् लम्बोधराय शान्दाय चन्द्रगर्वा गजाननाय गजानराय प्रभवे श्रीगणेशाय मङ्गलं पञ्चहस्ताय वन्द्याय पाशाम्बुशधराय च श्रीमदे गजकन्माय श्रीगणेशाय द्वैमातुराय वै बालाय हे महात्मने विकडाय कुवाहाय श्रीगणेशाय मङ्गलम् कृष्णीशृङ्गाय याचिताय या क्षिप्राविष्टा तदाय सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्बि यज्ञसोदाय सर्वविघ्ननिवारिणि दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय न्दुरारम्यवर्णाय नागमदोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं विघ्नहर्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायै तदन्दाय श्रीगणेशाय मङ्गळं समस्तगणनाथाय धूमके ददे त्रयक्षाय फलच्चन्द्राय श्रीगणेशायमम् चतुर्षीयाय मायाय सर्वविद्याप्रदायिने वक्ततुण्डाय पूजाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणे धण्ठ धण्ठरूपाय श्रीगणेशाय मङ्गलं कष्टाहर्ते द्विदेहाय भक्तिष्ठ जयदायिनी विनायकाय विभवे श्रीगणेशाय मङ्गलम् सत्य चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलं श्रीचामुण्डासु कण्ठप्रेमपुत्राय गवि मां गवासिनि द्वां त्रिशं रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकारिणी वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वाभकारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलं पञ्चहस्त यव्याय पाशाम्बुषधराय च श्रीमदे गजकन्माय श्रीगणेशाय मङ्गलं द्वैमातुराय बालाय कडाय गुवाहाय श्रीगणेशाय मङ्गलम् कृष्णी सृङ्गाय क्षिप्राविष्टा तदायिनी सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बि यज्ञसोदाय सर्वविघ्ननि दुर्वादलसुपूजाय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मय त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय मङ्गलं सिन्दूरारम्यवर्माय नागबन्धोदराय च आमोदाय प्रमोदाय त्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायै कदम्बाय श्रीगणेशाय मङ्गलं समस्तगणनाधाय विष्णुवे धूमके ददे प्रयक्षाय चन्द्राय श्रीगणेशाय मङ्गलं चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय पूजाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलाख्याय श्रेष्ठाय विनहरिणि उद्धण्ठन्ठरूपाय श्रीगणेशाय मङ्गलम् कष्टा हते द्विवेहाय भक्तेष्ट जयदायिनी विनायकाय विभवे य मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डा सुपुत्राय प्रसन्न श्रीराज